अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सर्वविपत्तितारिणी हरिस्मृतिस्सर्वविपत्तितारिणि सर्वसमृद्धिकारिणी अस्माकं सर्वेषां भगवद्भक्तानां करोनादिवैराणकृता सर्वत्वरपरिहारद्वारा स्मरणादिभयनिवृत्त्यर्थम् क्षेमस्थैर्यविजयाभयायुरारोग्यैश्वर्याभिवृद्ध्यर्थं श्रीपेदरमठाधीशानां श्रीविश्वेशतीर्थश्रीपादानां भारतीरमणमुख्यप्राणान्तर्गत श्रीमहाविष्णानुग्रहसिद्ध्यर्थं यथा यथाशक्ति यथामति भगवद्भक्तैः साकं श्रीविश्वेशतीर्थश्रीपादैः स्वप्नसूचिता श्रीविष्णुसहस्रनामस्तोत्रपारायणं नाम त्रे मन्त्रतपं च वयं सर्वे कुर्मः अनुज्ञां देहि ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य भगवान् वेदया अनुष्टप्छन्दः श्रीविश्वरूपे श्रीमहाविष्णुरदेवता श्रीमहाविष्णुःप्रसादसिद्धरते पारायणे विनियोगः ॐ नमो भगवते वासुदेवाय ॐ विश्वाय नमः ॐ ॐ विश्वं विष्णुरवषत्कारो भूतभूभवत्प्रभुः भूतकृद्भूतहृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविरां नेताप्रधानपुरुषेश्वरः नारसिंहव पुश्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानर्भूतदृमिधिरो यः सम्भवो भावनो भरत प्रभव प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो अप्रमियो केशः पद्मना भोमरः प्रभुः विश्वकर्मा मनस्तास्कविष्टः सविरोद्ध्रुवः अग्राह्य शाश्वत कृष्णो रोहिलाक्षः प्रदर्धनः परम् ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठः प्रजापतिः हिरण्यकर भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो धुराधर्षः कृतिरात्मवान् सुरेशः शरणं प्रजा भवः अहसंवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धःसिद्धिः सर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुरो वसुमनः सत्यः समात्मा संहितः समः अमोघः पुण्डरी काक्षो विषकर्मा रुद्रो बहुशिरा भरविश्वयो निश्रुतिश्रवाः अमृतशाश्वतस्थानुरवररोहो महातपः सर्वघः सर्वविद्भानुरविश्वक्सेनोदनार्सनः वेदो वेदविदुलिङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्टश्चतुर्भुजः सहिष्णर जगदाधिजः विदयो देत विश्वयोनिः पुनर्वसुः उपेन्द्रो मनः प्रांशुरमोघश्रुचिरोदितः अतीन्द्रः सङ्ग्रहः सर्वो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धरमहावीर्यो महाशक्तरमहाद्युतिः कनिरदेश्ववपुश्रीमाननीयात्मा महाधृतक महेश्वासोमहि भरता श्रीनिवासताङ्गतिः अनिरुद्धः सदानन्दो गोविन्दो गोविदाम्पतिः मरीचिरतमनोहंसस्वपर्णो भुजगोत्तमः हिरण्यनाभस्वतपाः पद्मनाभप्रजापतिः अमृत्युः सर्वधृक्सिंहसन्धाता सन्धिमा स्थिरः अजोतर्मरशनश्शास्ताविशुतात्मा सुरार्यः गुरुर्गुरुतमो गुरु धामः सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्वासतिरुदारदीः अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमुर्धा विश्वात्मा सहस्राक्षःसहस्रपात् आवरतनो निवृत्तात्मा संवृतः संप्रमरधनः अहसंवरतको वह्निरोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्करसत्कृतः साधर नरनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ठशिष्टकृच्छितिः सिद्धार्थस्सिद्धसंकल्पस्सिद्धितःसिद्धिसाधनः वृषा हि वृषभो विष्णुरवृषपरवा वृषोदरः वरधनो वरधमानश्च विवृत्तश्रुतिसागरः सुभृतो दुरुधरो वाग्निमहेन्द्रो वसुतोऽसुः नहीं करो पो प्रहत्रो पश्पिविष्ट प्रकाशना ओदस्ते जोदिदिधरा प्रकाशत्मा प्रतापना हम पृथस्पष्टा अक्षरों मंत्रसंधा हंसरभास करत्यति ही नमः शूद्धभवो पावनो नला आमह कामकृतकान्तह कामह कामप्रदप्रपहु कृगादिकृत्यगावरतो नीकमायो महाशनह विशिष्टशिष्ठेष्ठ शिखन्डीन उचारशः क्रोधह क्रोधकृतकरा विश्वभार महीधरः अच्युतः प्रतितः प्राणः प्राणधो असवनुजः अपां निधिरतिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्धस्कन्धरो धृरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्थारशूरशौर्यजनेश्वरः अनुकूलश्रतावरतः पद्मनाभोरविन्दाक्षः पद्मनभोरविन्दाक्षः पद्मगर्भशरीरभृत महतिरुद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविरहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरोहितो मार्गो हेतुरुदमोदर्सह महीधरो महाभगो वेगवानमिदर्शनः उद्भवक्षोभणो देवश्रीगर्भः परमेश्वरः

अणदः प्रणवः पृथुः हिरण्यगरभशत्रुघ्नो व्याप्तो वायुरथोऽक्षदः ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणप्रमाणं वीतं व्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तविष्ठो भूधर्मयूपो महामुखः नक्षत्रनेमिक्षत्रे क्षमक्षामः समीहनः यज्ञो महे च कृतस्सत्रं शताङ्गतिः विमुक्तात्मा सर्वज्ञोत्तमं सुव्रतः सुमुखस्सूक्ष्मस्य घोषस् सुतसृत मनोहरोधितक्रोधवीरबाहुरविदारणः स्वापनस्वशो व्यापीनैकात्मा नैककर्मकृत

शरीरी भूतभृदोपींद्रो भूरी दक्षिण सोमपोमृतपोमृदेपुर सत्तम विनयोजय सत्य संधोदाचारह सत्तापति जीवो विनयता साक्षी मुकुंदो मित्रम अंभोनिधीरनतात्मा महोदय अजो महाराव्योजितामोदन आनन्दो नन्दनो नन्दसप्तधर मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मे दिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्द सुषेनः कनकाङ्गदी गुह्यो गभीरोगहनो गुप्तश्चक्रगदाधरः वेधा कृष्णो दृढः सङ्करक्षणोच्चुतः वरुणो वरुणो रक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दीवन आदित्यो ज्योतिरादित्य सहिष्णुरगतिसप्तमः सुधन्वाः खण्डपरशरदरुणो द्रविणः प्रदः दिवप्रक्सर्वदृग्दासो वाचस्पतिरयो निजः त्रिसाम सामत्सामनिरवाणम्भेष संन्यासकृथ्यमश्शान्तो निष्ठाशान्तः परायणं शुभाङ्गशान्तितसृष्टा कुमुदः कुबलेशयः गोहितो गोपतृगोप्ता वृषभाक्षो वृषप्रियः अनिवरति निवृत्तात्मा संक्षेप्ता क्षेमृच्छिवः श्रीवत्सवत्सः श्रीवात्स श्रीपतिः श्रीमताम्बरः श्रीदश्रीश्रीनिवास श्रीनिधिश्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान लोकत्रयाश्रय सक्ष संग शो नंद रोदर गणेशर विजितात्मा विधेयत्मा सत्केर्तिन्न संशय उदीर्ण सर्वतक्षरनीश शाश्वत स्थि भूषयो भूषणो भूतर विशोक शोकनाशन अर्थिस्मा कुंभो शुद्धात्मा विशोधनः अनिरुद्धोः प्रतिरतः प्रद्युम्नोमितविक्रमः कालनेमिनिः वीरशौरिशूरिजनेश्वरः त्रिलोकात्म त्रिलोकेशः केशवः केशिहरिः कामदेवः कामपालः कामीकातकृतागमः अनिरुदेशवपुरवैष्णवीरोऽनन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोमरका महाकप्तर महायज्ञा महायज्ञो महाभिहि सबृष्ट सबृष्टो त्रमिश्चतेस्तोता नानप्रिया पूर्णा पूरायता नपुंनेकीर्तिरानामिहा मनोदावस्तीर्थकरो वसुरेता वसप्रदा हा वसप्रदोवा सुदेवो वसरो वसमना हा भिहि सतगते सतकर्ते सत्ता संभूत सर्परायणा शोरसे नुवाजर्षेष्ठ दर्पः दर्पदो दृप्तो धृधरोधा पराजितः विश्वमूर्तरमहामूर्तरदीप्तमूर्तिरमूर्तिमान्य अनेकमूर्तिरो व्यक्तशतमूर्तिश्शताननः एकोऽकः सवलः सुवर्णवर्णो त्यमेधरातरः तेजोविषोदिति सर्वशस्त्रपृताम्बरः प्रग्रहो निग्रहो विग्रहो नैकशम्भु कलाकृतः चतुर् मूर्तश्चतुरबाहुश्चतुर्वूहश्चतुरगतिः सहोदरादिह शुभांगो लोक सारंग सुतंतस्तम तवरधन इंद्र कर्म महाकर्मा कृतकर्मा कृतागम उद्भव सुंदर सुंदो रत्ननाभ सुलोचन अर्को आसन श्रृंगी लयंत सर्व विद्यी सुवर्ण बिंदु रक्षोभ्य सर्ववागीश्वरेश्वर महाहृदो महाभरत महाभूत महानिधि कुमुद कुंदर कुंद पावनो नील अमृतांशोऽसर्वघ्नः सर्वतोमुखः सुलभुरतःपनः निघ्रोदोदुम्बरो स्पृष्टश्चाणोरान्ध्रनिषूनः सहस्राक्षःसप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृभयनाशनःस्थूलोणो महान् अधृतस्वधृतस्वास्य प्राग् वंशवरधनः ृत्कथितो योगी योगीशः सर्वगामदः आश्रमश्रमणक्षामस्वपर्णो वायुवा हनः धनुर्धरो धनुर् वेदो दण्डोदमयितागमः अपराजितः सर्वसभो नियन्तानियमो यमःत्विकः सत्यसत्यधर्मपरायणः अभिप्रायः श्रुतिरुक् विभुः रविर्विरोधनः सूर्यः सवितारविरोधनः अनन्तो हुतोक्ता सुखदो नैकतो कृतः अनिरविणः सदा महर्षि लोकाधिष्ठानमद्भुतः अर्थ तथा सना सह शब्दा दिगर शब्दा सहर शिरस्शर वरी करा हां क्रूर देशलो रक्षो रक्षिनक्षम नंबरा हां विद्यप्रमोवी तथा या कुन्नेश्वर मनकीर्तना हां उत्तार अमृतस्वप्नाशा तो रक्षणसंतो जीवनफपरी आवस्थिता हां अनंतरोपो चतुरश्रोगभरात्मा दिशो व्यादिशो दिश अनादर भूर्भुवो लक्ष्मी सुवीरो रुचिरांग जन नूतन दन जन्मादर भीमो भीम पराक्रम आधारणिलोधाता पुष्प स प्रजागर ऊर्धक सर्पताचार प्राणद प्रणव पण प्रमाण प्राण निलय प्राणभृत प्राण जीवन तत्व तत्वत्मा जन्म मृत्युतरादिग भूर्भुवस्वस्तरस्ता सबता प्रतामह यज्ञो यज्ञपतरे यज्ञाङ्गो यज्ञकृत्य कृत्यज्ञ आत्मयो निःस्वयं दातो वैखानः सामृगायनः देवकीनन्दः स्रष्टाशतीशः पापनाशनः शङ्खभर्नन्दकीचक्रीशाङ्गागदाधरः अर्थाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ न इति वनमालीगरीषारङ्गी शङ्गीचक्रीचनन्दकी श्रीमान्नारायणो विष्णुरु वासुदेवोभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ न मैति श्रीराम राम रामेति रमे रामे, रामे मनोरमे सहस्रनाम तत्तुल्यं राम अच्युतानन्तगोविन्दो नामोच्चारणेषा सत्यं सत्यं वदाम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युताय नमः

न्ताय नमः अनन्ताय नमः गोविन्दाय नमः अच्छुताय नमः अनन्ताय नमः गोविन्दाय नमः अच्छुताय नमः अनन्ताय नमः गोविन्दाय नमः अच्छुताय नमः अनन्ताय नमः गोविन्दाय नमः

अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः श्रीराम दय राम दय दय राम राम श्रीराम दय राम दय दय राम राम श्रीराम दय राम दय दय राम राम श्रीरामदय राम जय जय राम राम श्रीरामदय जय दय राम राम श्रीरामदय राम जय जय राम राम श्रीरामदय रामदय जय राम राम श्रीरामदय रामदय दय राम राम श्रीरामदय रामदय जय राम राम यकालंसारसिन्धोरपरञ्च कूलं कृष्णाप्रदत्ताक्षयसिन्धुकूलं भवार्णवस्योत्तरणानुकूलं तमालनीलं धृत विश्वस्य मूलं विविधोरुलीलं भैष्मीविलोलं भी भुवनीकपालं भक्तालपालं प्रणम प्रणमामि बालम् उरूखलं दामवरेण बध्वा कर्षन् भवान् भूमित् निशे च कलिं खलं हरे विभिन्द्यपरे क्षीरोधे पृथुमतनसंसारितधा हरिनैवागृह्णाचितां किन्तु सुभवां पयः पायम् पायं प्रचिरनवनीतं च समदन् प्रपेदेनो तृप्तिं पत भगवतः पश्यत कृपाम् नमामि कृष्णम् प्रविलुप्तकृष्णम् स्मरामि बालं मनसा सतालं भजामि देवं दुरितो भावम् दयाभिरामम् दयितुम् निकामम् पञ्चमे स्वीयपर्याय कृष्णसेवामहोत्सवे विश्वेशतीर्थयतिना रचितम् पद्यपञ्चकम् श्रीकृष्णार्पणमस्तु